हर नमः पार्वतीपतये हर हर महादेव। जय गणपविनायकं भजे महागणपतेः वल्लीदेवसेनास्कान्धस्फुरणं जय जय सुब्रह्मण्योऽहं सित्सभेशा शिवसितं भगां जय जगदम्बिके தென்னாட்டுடைய சிவனே போற்றி எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி ओम रुद्ध्यास्पहं जैरणमसोपसद्यामित्रं देवमित्रतेजन्नोऽस्तोनु राधान् हविषा वर्तकिन्तः सतञ्जीवेम शरदस्य वीराः सर्वेषां देवी प्रसादेन दीर्घायुष्यमस्तु. Namaskaram. Welcome to Sagasrara Divine Rituals. Today we are going to perform the Navaratri 2025 special Day 1 Goddess Bala Tripura Sundari Tirusati Puja. We are going to start with Lord Ganesha Puja, then Puja Sankalpa and God Bala Tripura Sundari Puja. We are going now our group will start with Lord Ganesha Puja. ओम श्री महागणपतये नमः. आब्रह्मांड बिबीलिकान्ततनवृत्सुजृम्भवाडास्फुटं जाग्रत्स्वप्नसुषुप्तिवासगतजा सर्वत्र जादिं यतीं सा देवी जगदम्बिका भगवती श्रीराजराजेश्वरी श्रीविद्या गरुडानिधिशुभकरी भूजात् सदा श्रेयसे. शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. ॐ भूः प्राणानायं या ओम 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 भूर्भुवस्वरोम ममोपात्त समस्ते दुर्दक्षगद्वारा श्री परमेश्वराघ्नजा परमेश्वर प्रीत्यर्थम तदेव लग्नं सुदिनं तदेवादाराबलं चंद्रबलं तदेवा विद्याबलं दैवबलं तदैवा लक्ष्मीपते ते वाणीपते ते गौरीपतेश्चङ्कृजिकं स्मरामि अद्य करिष्यवाणस्य कर्मणः आरम्भाद्पूर्तिकालपर्यन्तं निर्विघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वरपूजां करिष्ये. अक्षतानुत्तरतो निरस्य अभवुभस्पृश्य तीर्थपात्रमलङ्कृत्य ओं कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्र स्तो ब्रह्मा मध्ये मातृगणाः स्मृताः अक्षौ सागरा सर्वे सप्तद्वीपा सुन्दरा गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु. दज्जलैः गणपतिबिम्बं प्रोक्ष्य ओं गणानाहं त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिस्सेदसादरं तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्. ओं नमो व्राधपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरं सर्वजनं मे समानय स्वाहा. भूर्भुवस्वरमस्मिन् बिम्बे सिद्धलक्ष्मी वल्लभा समेत महागणपतिं ध्यायामि महागणपतिम् आवाहयामि. ओं गं गणपतये नमः. आसनार्थम् अक्षतान् समर्पयामि. ओं गं गणपतये नमः. पादयोपाद्यं समर्पयामि. ओं गं गणपतये नमः. हस्तयोः अर्घ्यं समर्पयामि. ओं गं गणपतये नमः. मुखे आचमनीयं समर्पयामि. ओं गं गणपतये नमः. मधुवर्गं समर्पयामि. ओं गं गणपतये नमः. आभोहिष्ठामयोभुवस्थानभूर्जेतादने महेरणाकचक्षसे योगस्यूतमोरसस्य देहनः सुवीर्यो मातरः स्मारङ्कममो सख्या जन्मत आभोजनगताजनः. शुद्धोदकस्नानं समर्पयामि. स्नानानन्तरमाचमनीयं समर्पयामि. महागणपतये नमः. वस्त्रार्थम् उपवीधार्थम् आभरणार्थम् अलङ्करणार्थम् अक्षतान् समर्पयामि. महागणपतये नमः. दिव्यपरिमलश्रीः गन्धान्तारयामि. महागणपतये नमः. गन्धस्योपरि अलङ्करणार्थं हरिद्रा कुङ्कुमं समर्पयामि. महागणपतये नमः. मङ्गलाक्षतान् समर्पयामि. महागणपतये नमः. पुष्पमालां समर्पयामि. पुष्पैः सम्पूजयामि. ओं सुमुखाय नमः. ओं एकदन्ताय नमः. ओं कपिलाय नमः. ओं गजकर्णकाय नमः. ओं लम्बोदराय नमः. ओं विकटाय नमः. ओं विघ्नराजाय नमः. ओं विनायकाय नमः. ओं धूमकेतवे नमः. ओं गणाध्यक्षाय नमः. ओं बालचन्द्राय नमः. ओं गजाननाय नमः. ओं वक्रतुण्डाय नमः. ओं शूर्पकर्णाय नमः. ओं हेरम्भाय नमः.
ओम स्कंधपूर्वजाजर्भः वरसिद्धिविनाशकस्वामिने नमो नमः। नानाविधपरिमलपत्रपुष्पाणि समर्पयामि। महागणपतये नमः। धूपदीप नैवेद्यातीनाराध्य। ओम दशांकं कुंभलं धूपं सुकंतं च सुमनोहरम् आग्रेयः धूपोजं प्रतिगृह्यतां। महागणपतये नमः। सुगन्धधूपमाग्रापयामि। धूपानन्तरमाचमनीकं समर्पयामि। साध्यं त्रिवर्तिसंयुक्तं वर्णेना योजितं मया गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापहं। महागणपतये नमः। ज्ञानप्रदोषदीपं दर्शयामि। दीपानन्तरम् आचमनीकं समर्पयामि। नैवेद्यं प्रोक्षपरशिष्य ऊर्ध्ववस्वः बलेन परितं सर्वं त्रैलोक्यं च चराचरं परस्यास्य प्रदानेन सफलाश्च मनोरथाः। महागणपतये नमः। ओम प्रथमात्मने नमः। द्वितीयात्मने नमः। तृतीयात्मने नमः। तुरीयात्मने नमः। पंचमात्मने नमः। षष्ठात्मने नमः। महागणपतये नमः। कदलीफलं निवेदयामि। अनन्तरमाचमनीयं समर्पयामि। भूर्भुवस्वः कोकीफलसमायुक्तं नागवल्लितलययुतं कर्पूरसूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां। महागणपतये नमः। कर्पूरताम्बूलं निवेदयामि। अनन्तरमाचमनीयं समर्पयामि। समस्तोपचारान् समर्पयामि। ओम नमो व्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते स्थलंभोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अभीष्टवरदमहागणपतये नमो नमः। कर्पूरनीराजनं सन्दर्शयामि। अनन्तरम् आचमनीयं समर्पयामि। दिव्यरक्षां धारयामि। ओम हर। Please take the Ganapati Puja Karpura Arati. योपां पुष्पं वेधा पुष्पवान् वजावाहन् पशुमान् भवति। चन्द्रमा वाभां पुष्पं पुष्पवान् वजावाहन् पशुमान् भवति। एवं वेधा योपामायतनं वेधा आयतनवान् भवति। महागणपतये नमः। वेदोक्त मन्त्रपुष्पाञ्जलिं समर्पयामि। ओम गणपतिं प्रार्थ्य संकल्प्य ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम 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 भूर्भुवस्सुवं नमो भात समस्ते दुर्दक्षयद्वारा श्री परमेश्वराज्ञया परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे दिने शोभने मुहूर्त्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सखाब्दे अस्मिन् वर्तमाने व्यवहारिके पूर्वषट्टिसंवत्सराणां मध्ये स्वस्ति श्रीमङ्गलकर विश्वावसुनाम संवत्सरे दक्षिणाजने वर्षर्धौ कन्यामासे शुक्लपक्षे मङ्गलप्रथमायां शुभतिथौ वासरः वासरस्त्वद्य सोमवासरयुक्तायां हस्तानक्षत्रसंयुक्तायां शुभयोगशुभकरण एवं गुणसद्गुणसकलविशेषणचट्टायाम् अस्यां वर्तमानायां प्रथमायां शुभतिथौ ममोपात्तसमस्ते दुर्दक्षयद्वारा श्रीपरमेश्वराज्ञया परमेश्वरप्रीत्यर्थम् अस्य देवदेव्याः महादेव्याः श्रीमद्कलाण्डकोटिब्रह्माण्डराजत्याजाः जगज्जनन्याः जगत्रक्षणदीक्षिताजाः श्रीमद्दुर्गालक्ष्मी सरस्वती त्रिगुणात्मकस्वरूपिण्याजाः सर्वेषां भक्तभाजनस्य सकलसुखसौभाग्यप्राप्तिप्रदायिन्याजाः श्रीं बाला त्रिपुरसुन्दर्यम्बिकायाः परिपूर्णकृपाकटाक्षसिद्ध्यर्थम्। Now we are going to perform the Puja Sankalpa of our devotees. Karpagavalli and family. Kritika Nachatram Rishabharasi Karpagavalli. Sadabisha Nachatram Kumbarasi Sukumar. अस्य जमानस्य सह कुटुम्बस्य अवर्णीय नक्षत्र मेषरासु जातं लोकेश नामधेयं शतभिषण नक्षत्र कुंभरासु जातं सुजन नामधेयं जन्म नक्षत्र जन्मरासु जातं नाम नक्षत्रे नामरासु जातं सहस्रारा डिवैन रिचुअल्स नाम्नालंकृते अस्य यज्ञशालायां सर्वेषां यजमानकर्तॄणां सर्वेषां भक्तमहाजनानां
आचार्यवृद्धानां च सर्वेषां क्षेमस्थैर्यजय धैर्यजय शौर्य वीर्य विजय अभय भाग्य आयुः आरोग्य आनंद ऐश्वर्यानाम् अभिवृद्ध्यर्थम् अरोग दृढगात्रता सिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसाद सिद्ध्यर्थम् अस्मिन् आलयस्थित श्री सिद्धलक्ष्मी वल्लभा समेत महागणपतेः वल्ली देवसेना समेत शिवसुब्रह्मण्य स्वामिनः श्री विद्या वाञ्छाकल्पलता महागणपतेः श्री बाला त्रिपुरसुन्दरीजम्बिकायाः श्री महावाराह्यम्बिका क्षेत्रपाल वटुकनाथ भैरव स्वामिनः अधिदेवता वृते देवता नक्षत्र देवता सपरिवार देवता सहिता आदित्या नवग्रह देवताः नंदिकेश्वर स्वामी इत्यादि परिवार देवता सहितस्य सांब परमेश्वर सहिताजी श्री विद्या ललिता महात्रिपुरसुन्दरी भुवनेश्वरी राजराजेश्वरी परा भट्टारिका जाहा परिपूर्ण कृपा कटाक्षुद्धत्व विशेषता शरण्नवरात्रि पुण्यकाल प्रथम दिन सायंतरीय विशेषता श्रीमद् बाला त्रिपुरसुन्दरीजम्बिका जाहा परिपूर्ण कृपा कटाक्षुद्धत्तम कृपा कटाक्ष प्रसादेन च इतः पूर्वं क्रियमाणानाम् इतः परं करिष्यमाणानाम् इदानीं क्रियमाणानां समस्त कार्येषु निर्विघ्नता सिद्ध्यर्थं कार्येषु सर्वत्र सर्वदा कार्य अनुकूल वरप्रसाद सिद्ध्यर्थं समस्त कार्येषु मध्ये संभावित समस्त विघ्न चेतन पूर्वकं कार्येषु जगत्व विजगत्व प्राप्त्यर्थं समस्त तामसदोषाणां निवर्ति प्राप्त्यर्थं समस्त रूपेण मंगलाभप्त्यर्थं सर्वेषां महा बाला त्रिपुरसुन्दरीम्बिका प्रसादेन सर्वेषां भक्तमहाजनानां सकलविध अंतर्दृष्टि बहिर्दृष्टि आदि समस्त दृष्टिबाधा निवारणार्थं शत्रुबाधा निवारणार्थं क्षुत्रबाधा निवारणार्थं वृत्तिबाधा निवारणार्थं समस्त रूपेण मनस्संचरण निवारणार्थं मनक्लेश निवारणार्थं मनस्सोग निवारणार्थं मनश्चिंता निवारणार्थं मनस्संकट निवारणार्थं क्षणे क्षणे मनसा संतोषकर प्राप्ति सिद्ध्यर्थं समस्ते अप्राप्त लक्ष्मी निवारणार्थं प्राप्त लक्ष्मी धर्ममार्गेण चिरकाल संरक्षण प्राप्ति सिद्ध्यर्थं सर्वेषां भक्तमहाजनानां समस्त रूपेण मंगल अवाप्ति सिद्ध्यर्थं शरीरे संभूत सकलविध व्याधि उपद्रवानां निवर्ति द्वारा आरोग्य दृढ़गात्र दीर्घ आयुष्यता प्राप्ति सिद्ध्यर्थं शुभंकलीलां सौलभ्य सौशील्य सौश्रिय सौमुख्य दीर्घ सौमंगल्य प्राप्ति सिद्ध्यर्थं श्री बाला त्रिपुरसुन्दरीम्बिका विशेष अनुग्रहेण च सर्वेषां विद्यार्थीनां धर्ममार्गेण सकल विद्या पठने पाठने गरणे मरणे लेखने पूरणे अभ्यास अभिवृद्धि प्राप्ति सिद्ध्यर्थं अक्षरलक्षण लिखितमूल परीक्षायां प्रथमश्रेण्य प्राप्ति सिद्ध्यर्थं गंगा प्रवाहेन वाक्यराश वाक्साधुर्य प्राप्त्यर्थं मधी मेधा प्रज्ञा सिद्धि अभिवृद्धि प्राप्त्यर्थं समस्त परीक्षादि विषये प्रथमश्रेण्य प्राप्ति सिद्ध्यर्थं समस्त रूपेण मंगल अवाप्ति सिद्ध्यर्थं सर्वेषां दंपतीनामन्योन्य ऐक्यमत्य प्राप्त्यर्थं सर्वेषां पुत्रार्थीनाम् उचितकाले सत्सन्तान जीवत्सुपुत्र जीवत्सुपुत्री अवाप्ति सिद्ध्यर्थं तत्विषये संभावित समस्त विघ्न तामस दोषाणां निवारणार्थं अतिशीघ्रमेव मनसी संकल्पित समस्त प्रार्थनाः पूर्णफलितप्राप्ति सिद्ध्यर्थं सकलविध कष्टनष्टादीनां निवृत्तिद्वारा भविष्यत्काले सदा संतोषकर सकल सौभाग्यकर सकल संपत्कर सकल श्रेयस्कर प्राप्ति सिद्धिद्वारा शरण्नवरात्रि पुण्यकाल पदवतिर सायंतनीय विशेषदा श्री बाला त्रिपुरसुन्दरीम्बिका यदा शक्ति ध्यान आवाहनादि षोडशोपचार पूजा पुरस्सरे श्री बाला त्रिपुरसुन्दरी दिव्य शरणारविन्दयोः असंचर निष्कपट ज्ञान वैराग्यता भक्ति सिद्धिद्वारा श्री बाला त्रिपुरसुन्दरीम्बिका मूलमंत्र त्रिशति नामार्चन पूजां करिष्ये तेन परमेश्वरं प्रीणजानीं अक्षतानुतरतो निरस्य अपवुपस्पृश्य अद विघ्नेश्वरं प्रार्थ्य ओं सुमुखस्येकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्षो भालचन्द्रगजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः कलासंख्यानि नामानि यः पठेत् शृणुयात् विद्यारम्भे विभागेषु प्रवेशे निर्गमे तथा संक्रामे सर्वकार्येषु विघ्नस्तस्य न जायते मन्त्रहीरं गजाहीरं भक्तिहीरं गणाधिपा यत्पूजितं मया देवा परिपूर्णं तदस्तु ते नमो नमो गणेशाय नमस्ते शिवशूनवे ममाभि
Please take the Ganapati Puja Prasada. अस्य श्री आसनमहामन्त्रस्य पृथिव्या मेरुपृषि सुदलं चिन्तः कूर्मो देवतासने विनियोगः पृथिवी त्वया धृता लोका देवी त्वमुष्णा धृता त्वं सुधारय मां देवी पवित्रं गुरुशासनम् ध्वज ओम शरासनाय वीरासनाय योगासनाय आधारशक्तिकमलासनाय इति शुकासने उपविश्य ओम अदय तीर्थपात्रमलङ्कृत्य ओम अग्निन्धूतं मृडीमहे होदारं स्ववेदसम्मस्य यज्ञस्य सुकृतं राम ह्रीं रूं ह्रीं रौं रः रमरवरजुम् अग्निमण्डलाय नमः ओम धूम्रार्षिदशकलादिभ्यो नमः ओम आसत्येन सावर्धमानोन्वेषगेनमृतं मर्त्यं च हिरण्येन सवितारधेनादे भोजादिभुवना विपश्यन् हां हीं हूं हैं हौं हः हमलवरजुम् आदित्यमण्डलाय नमः तभिन्यासमाः ओम आभ्याज स्वसमेत सोमवाचस्य संकते सां सीं सूं सैं सौं सः सबलवरजुं सोमण्डलाय नमः अमृतादिषोडशकलादिभ्यो नमः ओम कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्रस्थो ब्रह्मा मध्ये मातृगुणाश्रितः उक्षौ साकरा सर्वे सप्तद्वीपा सुन्दरा ऋग्वेदो यजुर्वेदो सामवेदोऽप्यदर्पणः अङ्गैः च सहिता सर्वे कलशाम्बसमाश्रिताः आजान्त देवी पूजार्थं दुरितक्षयकारका गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु ओम स्वधा देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नस्तुष्टिप्रचोदयात् ओं स्वधा देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नस्तुष्टिप्रचोदयात् ओं स्वधा देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नस्तुष्टिप्रचोदयात् ओं स्वधा देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नस्तुष्टिप्रचोदयात् ओं स्वधा देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नस्तुष्टिप्रचोदयात् ओं स्वधा देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नस्तुष्टिप्रचोदयात् ओं स्वधा देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नस्तुष्टिप्रचोदयात् ओं स्वधा देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नस्तुष्टिप्रचोदयात् तीर्थपात्रे तीर्थदेवताभ्यो नमः सकलाराधनैः स्वर्चितं दज्जलिः देवीबिम्बं प्रोक्ष्य पूजाद्रव्याणि च प्रोक्ष्य पूजामण्डपं च प्रोक्ष्य स्वात्मानं प्रोक्ष्य सर्वं देवीमयं भावयेत् ओम हे कंडे सुस्वरे पीठे गंडात्वनिभूषिते वातयन्तिपुरानन्दे घण्टादेवं प्रबोधयेत् सर्ववाद्योत्तमे कंडे देवानां वल्लभे शुभे देवी पूजनकालोऽयं त्वां तु सम्पूजयाम्यहं गण्डोपरिस्थवृषभे वृषभाजर्मः सर्वं देशे रुद्राजर्मः गणां देशे विष्णुवेर्म जाह्नुं देशे ब्रह्मणेर्म दण्डे शिवाजर्मः नाळे ब्रह्मेन्द्रदेवताभ्यो नमोष्टे वायुदेवाय नमः जिह्वायां सरस्वतीर्म सुशिरे सोमदेवाजर्मः कण्ठादेवताभ्यो नमः समस्तोपचारान् समर्पयामि आगमार्थं तदेवानलाञ्चनम् इति कण्ठां सन्ताट्य ओं दीपदेवी महादेवी शुभं भवतु मे सदा यावत् पूजा समाप्तिः स्यात् तावत् प्रज्वलतु स्थिरा सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते ऐश्वर्यमाजुरारोग्यं मङ्गलं देहि मे शुभे दीपदेवी नमः दीपमहालक्ष्मी नमः प्रार्थनापूर्वकनमस्कारान् समर्पयामि ओम देहो देवारज प्रोक्तो जीवो देवसनातनः त्यजेदज्ञानमाल्यं सोऽहं भावेन पूजयेत् ओम आत्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामि वाप्मा पूजासुग्स्वाहा अंतरात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामि वाप्मा पूजासुग्स्वाहा परमात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामि वाप्मा पूजासुग्स्वाहा हंस हंसाज विद्महे परमहंसाज धीमहि तन्नो हंस प्रचोदयात् हंस हंसाज विद्महे परमहंसाज धीमहि तन्नो हंस प्रचोदयात् हंस हंसाज विद्महे परमहंसाज धीमहि हंसो तन्नो हंस प्रचोदयात् ओम आमात्मने नमः मन्दरात्मने नमः ओम परमात्मने नमः ह्रीं ज्ञानात्मने नमः आत्मदेवताभ्यो नमः समस्तोपचारान् समर्पयामि ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः आनन्दवानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधरूपं योगीन्द्रमेट्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं भजामि नित्यानन्दं परमसुखदं हे परं ज्ञानमूर्तिं विश्वाधीतं गणसदृशं तत्त्वमस्यातिलक्ष्यं एकं नित्यं विवरवचनं सर्वदी साक्षिभूतं भावाधीतं दृढरगितं सद्गुरुं तं नमामि
ओम शिवाचार्यपर्यन्तां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्रीगुरुपरमगुरुपरमेष्टिगुरुचरणारविन्दां नमः। ओम गुं गुरुभ्यो नमः। गं गणपतये नमः। ह्रीं देवीं जै नमः। क्षेत्रपालकान् योगिनीभ्यो नमः। समस्तोपचारान् समर्पयामि। अधे सामान्यार्घ्यजलेन देवी बिम्बं प्रोक्ष्य ओं रहस्राज नमः। ओं श्रीं ह्रीं क्लीं ओं श्रीं ह्रीं क्लीं महामण्डूकाय नमः। कालाग्निरुद्राय नमः। मूलप्रकृतिः नमः। ओं आधारशक्ति नमः। ओं आदिकूर्माय नमः। ओं अनन्ताय नमः। ओं वराहाय नमः। ओं अमृतार्णवाय नमः। ओं रत्नद्वीपाय नमः। ओं हेमगरजे नमः। ओं नन्दनोद्यानाय नमः। ओं मणिभूतलाय नमः। ओं रत्नमण्डपाय नमः। ओं नवरत्नाजी नमः। ओं स्वर्णसिंहासनाय नमः। ओं धर्माय नमः। ओं ज्ञानाय नमः। ओं वैराग्याय नमः। ओं ऐश्वर्याय नमः। ओम अधर्माय नमः। ओम अज्ञानाय नमः। ओम अवैराग्याय नमः। ओम अनैश्वर्याय नमः। ओम आनन्दगन्त ओम पद्माय नमः। ओम आनन्दगन्ताय नमः। ओम सम्मिन्नाराय नमः। ओम प्रकृतिमजभद्रेभ्यो नमः। ओम विकृतिमजकेसरेभ्यो नमः। ओम पञ्चाशत्वर्णकर्णिकायै नमः। ओम अम्मर्गमण्डलाय नमः। ओम सूर्यमण्डलाय नमः। ओम सोममण्डलाय नमः। ओम आमात्मने नमः। अम् अन्तरात्मने नमः। ओम परमात्मने नमः। ह्रीं ज्ञानात्मने नमः। ओम मायादत्वात्मने नमः। विद्यादत्वात्मने नमः। कलादत्वात्मने नमः। ओं परतत्वात्मने नमः। ओं श्री भालात्रिपुरसुन्दरी संयोग योगपद्मपीडासनाय नमः। ओं पूर्वादि ब्राह्मी नमः। माहेश्वरी नमः। गौमारजी नमः। वैष्णवजी नमः। वाराही नमः। माहेन्द्री नमः। चामुण्डाजी नमः। महालक्ष्म्यै नमः। तन्मध्ये देवीं ध्यायेत्। अरुणकिरणझालैरञ्जिताशावकाशा विधृतझपपटीका पुस्तकाभीतिहस्ता इतरवरकराट्या पुल्लकल्हारसंस्था निवसतु हृतिबाला नित्यकल्याणशीला। ओम श्री बालात्रिपुरसुन्दरी अमृत चैतन्यमूर्तिं कल्पयामि नमः। ओम जातवेदसे सुनवाम सोममराधि यतोऽन्तः दिवेतः सनपरिषदे दुर्गान् विश्वा नावेव सिन्धुं दुरितात्यग्निः। ओम कन्यकाजी विद्महे लीला विनोदिनी धीमहि तन्नो बाला प्रचोदयात्। ओम ऐं क्लीं सौः सौ क्लीं ऐं ऐं क्लीं सौः योगभालाम्बाजी नमो नमः। ओं महाउत्पवनान्दस्ते कारणानन्दविग्रहे सर्वभूतहिते मातः ये ह्येहि परमेश्वरी ये ह्येहि देवदेवेशी त्रिपुरदेवपूजिते परामृतप्रिये शीघ्रं सान्निध्यं गुरुसिद्धिते देवेशि भक्तसुलभे सर्वाभरणसंयुते यावत्त्वां वसुगिष्यामि तावत्त्वं सुस्थिरा भव। अस्मिन् बिम्बे श्रीबालात्रिपुरसुन्दरीं ध्यायामि। बालात्रिपुरसुन्दरीम् आवाहयामि। अस्य श्री प्राणप्रतिष्ठा महामन्त्रस्य ब्रह्म विष्णुमहेश्वरा ऋषयः ऋग्यजुस्सामतिर्वाणसिन्धां श्री सकलजगत्सृष्टिस्थितिसंहारकारणि प्राणशक्तिपरा देवता आं बीजं ह्रीं शक्तिः क्रों कीलकं प्राणप्रतिष्ठार्थे जपे विनियोगः। आमङ्गुष्ठाभ्यां नमः। ह्रीं दर्शनीभ्यां नमः। क्रों मध्यमाभ्यां नमः। आमनामिकाभ्यां नमः। ह्रीं करटिकाभ्यां नमः। क्रों करधलकरपृष्ठाभ्यां नमः। आं हृदयाय नमः। ह्रीं शिरसे स्वाहा। क्रों शिखाजी वषडे आं कवचाजहुं। ह्रीं नेत्रत्रयाज औषधे क्रोमस्त्राजपट् भूर्भुवस्रोमिदिग्बन्तः ध्यानं रक्ताम्भोधिस्तबोधोल्लसधरुणसरोजातिरूटाकराब्जैः वासं कोदण्डमिक्षूद्भवमणिगुणव्यङ्कुशं पञ्चपाडान् बिभ्राडासुरकपालातरुणलसिता वीनवक्षोरुहाट्या देवी बालार्घवर्णा भवतु सुखकरिप्राणशक्तिपरा नः। आं ह्रीं क्रों क्रों ह्रीं आं यरलवशससहों हंसः सोऽहं सोऽहं हंसः आं यां रां लं वं शं शं संहं लमक्षम्। अस्मिन् बिम्बे श्रीबालात्रिपुरसुन्दरी प्राणा इह प्राणाः मूर्तौ जीवः स्थितः सर्वेन्द्रियाणि वाङ्मनः त्वक्चक्षुः श्रोत्रजिह्वाघ्राणवाक्पाणिपादे वायुवस्थानि प्राणोभानं यानोदानसमानः इहैवागत्य स्वस्ति सुखं चिरं तिष्ठन्तु स्वाहा। सान्निध्यं गुरु गुरु स्वाहा। असूनिधे पुनर्स्मासुक्षु पुनः प्राणविहनो देहि भोगं जोग्वस्यं सूर्यमुच्छरन्तवनमधे प्रलजाः न स्वस्ति। आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव सम्मुखी भव अवकुण्ठिता भव सुप्रीता भव सुप्रसन्ना भव वरता भव। देवी प्रसीद प्रसीदा देवी प्रसीद प्रसीता। वंदन धेनु योनि बत्म नमस्कार मुद्रां पतस्य
देवी सर्वजगन्महते यावत् सूर्यचन्द्रावतारकं तावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधि भवे इति विज्ञाप्य सान्निध्यं कुरु कुरु स्वाहा। ओम प्राणप्रतिष्ठापनकाले बालात् सुन्दरी प्राणसिद्धीर्मो नमः इदम् अमृतोपहारं नवेदजामि अनन्तरमाचमनीयं समर्पयामि। ओम ऐं कारासनगीतां रसिकां सौक्लीं कलां बिभ्रतीं सौवर्णां भरधारिणीं वरसुधा दौदाङ्करङ्कोज्ज्वलां वन्दे पुस्तकपाशसाङ्कुशजपशक्पासुरोत्युत्करां ताम्भारां त्रिपुरां परात्परकलां षट्चक्रसञ्चारिणीं। ॐ श्रीबालात्रिपुरसुन्दरी नमः ध्यायामि। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेतो मावह। ओम सर्वमंगलमांगल्ये भक्ताभीष्टप्रदायिनी आवाहयामि देवी त्वां सुप्रीता भव सर्वदा। ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः सौभाग्ययोगबालाम्बाजी नमः आवाहयामि। तां मावहजातवेतो लक्ष्मीवरपगामिनीं यस्यां हिरण्यं विन्ध्ये जङ्गामस्वं पुरुषाडहं बालाम्बिके महादेवी पूर्णचन्द्रनिभारणे सिंहासनमिदं देवी गृहाणसुरबन्धिते। ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः योगबालात्रिपुरसुन्दरी नमः रत्नसिंहासनार्थमक्षतान् समर्पयामि। अश्वभूर्वामृतमध्यां हस्तिनाथप्रबोधिनीं शिखन्देवीं वक्फजे श्रीर्मादेवीर्जुषतां सूर्यायुधनिभे स्फूर्ते स्वरत्रत्नविभूषिते पाद्यं गृहाण देवेशी सर्वकल्याणकारिणी। ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीसौभाग्ययोगबालात्रिपुरसुन्दरी नमः पादयोः पाद्यं समर्पयामि। ओम गां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णान्ताविहोपक्वजे श्रियं सुवासिजलं रम्यं कस्तूरिपङ्कमिश्रितं गन्धपुष्पाक्षतैर्युक्तम् अर्घ्यां दास्यामि सुन्दरी। ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीसौभाग्ययोगबालात्रिपुरसुन्दरी नमो नमः हस्तयोः अर्घ्यं समर्पयामि। चन्द्रां प्रभासां यशसाज्वलन्तीं सकल्लोके देवजुष्टामुदारां तां भद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां वृणे सुवर्णकलशानीतं चन्दनाकरसुङ्कितं गृहाणाचवरं देवीमजाधत्वं सुरेश्वरी। ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीसौभाग्ययोगबालात्रिपुरसुन्दरी नमः मुखे आचमनीयं समर्पयामि। ओम मध्वाज्यदति संयुक्तं शर्करा क्षीरमिश्रितं पंचामृतस्नानमितं गृहाण परमेश्वरी। ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीसौभाग्ययोगबालात्रिपुरसुन्दरी नमः पंचामृतस्नानं समर्पयामि। ओम आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा दन्तमाजान्तराजाश्च बाह्या अलक्ष्मीः। गङ्गाजलम् अजानीतं महादेवसरस्थितं शुद्धोदकस्नानमितं गृहाण परमेश्वरी। ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीसौभाग्ययोगबालात्रिपुरसुन्दरी नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरमाचमनीयं समर्पयामि। ओम उभयधुमां देवसखकीर्तिश्चमनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं तथातु मे सुरार्चिताङ्घ्रियुगले दुगूरवसरप्रिये वस्त्रयुक्तं प्रदास्यामि गृहाण त्रिपुरेश्वरी। ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीसौभाग्ययोगबालात्रिपुरसुन्दरी नमः सकञ्चुकवस्त्रार्थमक्षतान् समर्पयामि। ओम क्षुद्भिपासामलां ज्येष्ठामलक्ष्मीरणासजां जहम् अभूतिमसमृत्युञ्च सर्वान्नरणतमे गृहात् स्वर्णतन्तुसमुद्भूतं रक्तवर्णेन शोभितं भक्त्या दत्तं मया देवी कञ्चुकं प्रतिगृह्यताम्। ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीसौभाग्ययोगबालात्रिपुरसुन्दरी नमः कञ्चुकार्थमक्षतान् समर्पयामि।
ॐ गन्धद्वारान्तरादर्शां नित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानां तामिहोपक्वजे श्रीजौ ॐ कर्पूरागर कस्तूरीरोचनादिसुसंयुतम् अष्टगन्धं प्रदास्यामि स्वीकुरुष्व शुभप्रदे ॐ ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीसौभाग्ययोगबाला त्रिभुवनतरजीर्मः दिव्यपरिमलगन्धान् धारयामि ॐ लक्ष्मीवशीकरणचूर्णसकोधरारीदुत्पादपङ्कजरजांसि शिवे जगन्ति हरिद्रासुपदा चैव स्त्रीणां सौभाग्यदाजिनी कुङ्कुमं च मजादत्तं गृहाण सुरवन्दिते ॐ ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः सौभाग्यश्रीयोगबाला त्रिभुवनतरजीर्मः हरिद्रा कुङ्कुमं समर्पयामि ॐ मनसखा वमागोतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मजिश्रेषगतामिषः शुद्धस्वर्णकृतं देवी माङ्गल्यं मङ्गलप्रदं सर्वमङ्गलमाङ्गल्यं गृहाण त्रिपुरेश्वरी ॐ ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीबाला त्रिभुवनतरजीर्मः मङ्गलसूत्रार्थम् अक्षदान् समर्पयामि ॐ गर्धमेन प्रजा भूतामगिसम्भवकर्तमा शिखं वासिकमे कुले मातरं वत्पमालिनीं मल्लिकाजादिकुसुमैः सम्पकैर्वकुलैरभिं सदभद्रैश्च गल्हारैः पूजयामि वरप्रदे ॐ ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्रीयोगबाला त्रिभुवनतरजीर्मः पुष्पमालां समर्पयामि पुष्पैः सम्पूजयामि ॐ अद देवीं ध्यायेत् ॐ अरुणकिरणझालैरञ्जिता शावकाशां विधृतधवपटीका पुस्तका भीतिहस्ता इधरवरकराट्या पुल्लकल्हारसंस्था निवसतु हृतिबाला नित्यकल्याणशीला ॐ कन्यकाजीवित्वहे लीला विरोधिनीतिमहि तन्नो बाला प्रचोदयात् ॐ ऐंकाररूपाजीर्वः ॐ ऐंकारलजाजीर्वः ॐ ऐं पदप्रियाजीर्वः ॐ ऐंकाररूपिण्यीर्वः ॐ ऐंकारवरवर्णिनीर्वः ॐ ऐंकारबीजसर्वस्वाजीर्वः ॐ ऐंकाराकारशोभिताजीर्वः ॐ ऐंकारवरधाराट्याजीर्वः ॐ ऐंकारवररूपिण्यीर्वः ॐ ऐंकारब्रह्मविद्याजीर्वः ॐ ऐंकारप्रसुरेश्वरजीर्वः ॐ ऐंकारजपसन्तुष्टाजीर्वः ॐ ऐंकारामृतजीर्वः ॐ ऐंकारवलासीनाजीर्वः ॐ ऐंकारगुणरूपिण्यीर्वः ॐ ऐंकारब्रह्मसदनाजीर्वः ॐ ऐंकारप्रकटेश्वरजीर्वः ॐ ऐंकारशक्तिवरदाजीर्वः ॐ ऐंकाराप्लुतवैभवाजीर्वः ॐ ऐंकारामितसम्पन्नाजीर्वः ॐ ऐंकाराच्युतरूपिण्यीर्वः ॐ ऐंकारजपसुप्रीताजीर्वः ॐ ऐंकारप्रभवाजीर्वः ॐ ऐंकारविश्वजनन्नीर्वः ॐ ऐंकारब्रह्मवन्दिताजीर्वः ॐ ऐंकारवेद्याजीर्वः ॐ ऐंकारपूज्याजीर्वः ॐ ऐंकारपीठिकाजीर्वः ॐ ऐंकारवाच्याजीर्वः ॐ ऐंकारचिन्त्याजीर्वः ॐ ऐं शरीरण्यीर्वः ॐ ऐंकारामृतरूपाजीर्वः ॐ ऐंकारविजगेश्वरनीर्वः ॐ ऐंकारभार्गवीविद्याजीर्वः ॐ ऐंकारजपवैभवाजीर्वः ॐ ऐंकारगुणरूपाजीर्वः ॐ ऐंकारप्रियरूपिण्यीर्वः ॐ क्लींकाररूपाजीर्वः ॐ क्लींकारणलजाजीर्वः ॐ क्लीं पदप्रियाजीर्वः ॐ क्लींकारकीर्तिचित्रूपाजीर्वः ॐ क्लींकारकीर्तिदाजिन्नीर्वः ॐ क्लींकारगिह्नरीपूज्याजीर्वः ॐ क्लींकारगिंसुकप्रियाजीर्वः ॐ क्लींकारगिल्बिषहरजीर्वः ॐ क्लींकारविश्वरूपिण्यीर्वः ॐ क्लींकारवशिण्यीर्वः ॐ क्लींकारानङ्करूपिण्यीर्वः ॐ क्लींकारवदनाजीर्वः ॐ क्लींकारागिरवश्यदाजीर्वः ॐ क्लींकारमोदिन्नीर्वः ॐ क्लींकारहरवन्दिताजीर्वः ॐ क्लींकारशम्भररिपभैरवः ॐ क्लींकारकीर्तिदाजीर्वः ॐ क्लींकारमन्मथशक्तिर्वः ॐ क्लींकारवंशवर्धिनीर्वः क्लींकारप्रियाजीर्वः क्लींकारप्रिया ॐ क्लींकारकृष्णसम्पूज्याजीर्वः ॐ क्लीं क्लीं किञ्जल्कसन्निपाजीर्वः ॐ क्लींकारवशकाजीर्वः ॐ क्लींकारनिखिलेश्वरनीर्वः ॐ क्लींकारधारण्यीर्वः ॐ क्लींकारब्रह्मपूजिताजीर्वः ॐ क्लींकारलाभवदनाजीर्वः ॐ क्लींकारणोभरप्रियाजीर्वः ॐ क्लींकारभवनान्तस्ताजीर्वः ॐ क्लीं क्लीं कालस्वरूपिण्यीर्वः ॐ क्लींकारसौतमध्यस्थाजीर्वः ॐ क्लींकारकृत्तिवासन्नीर्वः ॐ क्लींकारचक्रनलजाजीर्वः ॐ क्लीं क्लीं किंपुरुषार्चिताजीर्वः
ओम क्लीं कारकमलासीना जीर्वः ओम क्लीं क्लीं गंधर्वपूजिता जीर्वः ओम क्लीं कारवासिन्नीर्वः ओम क्लीं कारकृतनाशिन्नीर्वः ओम क्लीं कारतिलकामोथा जीर्वः ओम क्लीं कारग्रीडसंप्रभा जीर्वः ओम क्लीं कारविश्वसृष्ट्यम्भा जीर्वः ओम क्लीं कारविश्वमालिन्नीर्वः ओम क्लीं कारगत्ससम्पूर्णा जीर्वः ओम क्लीं क्लीं कृपीटवासिन्नीर्वः ओम क्लीं माजाक्रीडविद्वेषीर्वः ओम क्लीं क्लीं कारगृभाणतीर्वः ओम क्लीं कारविश्वाजीर्वः ओम क्लीं कारविश्वसंप्रमकारिण्यर्वः ओम क्लीं कारविश्वरूपाजीर्वः ओम क्लीं कारविश्वमोहिनीर्वः ओम क्लीं माजाकृतिपदनाजीर्वः ओम क्लीं क्लीं वंशविवर्धिन्नीर्वः ओम क्लीं कारसुन्दरीरूपाजीर्वः ओम क्लीं कारहरिपूजिताजीर्वः ओम क्लीं कारगुणरूपाजीर्वः ओम क्लीं कारकमलप्रियाजीर्वः ओम क्लीं कारकमलप्रियाजीर्वः ओम सौकाररूपाजीर्वः ओम सौकारनलजाजीर्वः ओम सौपदप्रियाजीर्वः ओम सौकारसारसदनाजीर्वः ओम सौकारसत्यवादिन्नीर्वः ओम सौप्रासादसमासीनाजीर्वः ओम सौकारसाधनप्रियाजीर्वः ओम सौकारकल्पलतिकाजीर्वः ओम सौकारभक्तदोषिन्नीर्वः ओम सौकारसौभरीपूज्याजीर्वः ओम सौकारप्रियसादिन्नीर्वः ओम सौकारपरमाशक्तीर्वः ओम सौकाररत्नधाजिन्नीर्वः ओम सौकारसौम्यसुभगाजीर्वः ओम सौकारसौम्यवदनाजीर्वः ओम सौकारवरधाजिन्नीर्वः ओम सौकारसुभकानन्दाजीर्वः ओम सौकारभगभूजिताजीर्वः ओम सौकारसम्भवाजीर्वः ओम सौकारनिखिलेश्वरनीर्वः ओम सौकारविश्वाजीर्वः ओम सौकारविश्वसम्प्रमकारिण्यर्वः ओम सौकारविभवानन्दाजीर्वः ओम सौकारविभवप्रदाजीर्वः ओम सौकारसम्पदाधाराजीर्वः ओम सौः सौः सौभाग्यवर्धिन्नीर्वः ओम सौकारसत्त्वसम्पन्नाजीर्वः ओम सौकारसर्वभरताजीर्वः ओम सौकारसनकार्चिताजीर्वः ओम सौकारसर्वभरताजीर्वः ओम सौकारकौतुकप्रीताजीर्वः ओम सौकारमोहनाकृतीर्वः ओम सौकारसच्चिदानन्दाजीर्वः ओम सौकाररिपुनाशिन्नीर्वः ओम सौकारसान्त्रहृतजाजीर्वः ओम सौकारब्रह्मपूजिताजीर्वः ओम सौकारवेद्याजीर्वः ओम सौकारसाधकाभीष्टदाजिन्नीर्वः ओम सौकारसाध्यसम्भूज्याजीर्वः ओम सौकारसुरपूजिताजीर्वः ओम सौकारसकलाकाराजीर्वः ओम सौकारहरिपूजिताजीर्वः ओम सौकारमातृचित्रूपाजीर्वः ओम सौकारवापनाशिन्नीर्वः ओम सौकारजुगलाकाराजीर्वः ओम सौकारसूर्यवन्दिताजीर्वः ओम सौकारसेव्याजीर्वः ओम सौकारवानसार्चितपातुकाजीर्वः ओम सौकारवस्याजीर्वः ओम सौकारसखीजनवरार्चिताजीर्वः ओम सौकारसम्प्रदायज्ञाजीर्वः ओम सौः सौः बीजस्वरूपिण्यर्वः ओम सौकारसम्पदाधाराजीर्वः ओम सौकारसुखरूपिण्यर्वः ओम सौकारसर्वचैतन्याजीर्वः ओम सौः सर्वाभूतविनाशिन्यर्वः ओम सौकारसौख्यनरजाजीर्वः ओम सौकारसकलेश्वरनीर्वः ओम सौकाररूपकल्याणनीर्वः ओम सौकारबीजवासिन्नीर्वः ओम सौकारविद्रुमाराध्याजीर्वः ओम सौः सौः सद्भिर्निषेविताजीर्वः ओम सौकाररससल्लाभाजीर्वः ओम सौः सौः सौरमण्डलकाजीर्वः ओम सौकाररससम्पूर्णाजीर्वः ओम सौकारसिन्धुरूपिण्यर्वः ओम सौकारविडनरजाजीर्वः ओम सौकारसगुणेश्वरनीर्वः ओम सौः सौः पराशक्तिर्वः ओम सौः सौः साम्राज्यविजयप्रदाजीर्वः ओम ऐं क्लीं सौः बीजनलजाजीर्वः ओम ऐं क्लीं सौः पदभूषिताजीर्वः ओम ऐं क्लीं सौः ऐन्द्रभवनाजीर्वः ओम ऐं क्लीं सौः सबलात्मिकाजीर्वः ओम ऐं क्लीं सौः संसारान्तस्ताजीर्वः ओम ऐं क्लीं सौः योगिनीप्रजाजीर्वः ओम ऐं क्लीं सौः ब्रह्मपूज्याजीर्वः ओम ऐं क्लीं सौः हरिवन्दिताजीर्वः ओम ऐं क्लीं सौः सान्दरन्मुक्ताजीर्वः ओम ऐं क्लीं सौः अस्य मार्गगाजीर्वः ओम ऐं क्लीं सौः कुलकुम्भस्ताजीर्वः ओम ऐं क्लीं सौः पडपञ्चमजीर्वः ओम ऐं क्लीं सौः भैरवसंस्थाजीर्वः ओम ऐं क्लीं सौः कल्पकासनाजीर्वः ओम ऐं क्लीं सौः चित्प्रभाजीर्वः ओम ऐं क्लीं सौः सिन्धिदार्थदाजीर्वः ओम ऐं क्लीं सौः गुरुकुल्लाम्बाजीर्वः ओम ऐं क्लीं सौः धर्मचारण्यर्वः ओम ऐं क्लीं सौः गुणपाराध्याजीर्वः ओम ऐं क्लीं सौः सौम्यसुन्दरजीर्वः ओम ऐं क्लीं सौः षोडशकलाजीर्वः ओम ऐं क्लीं सौः सुकुमारण्यर्वः ओम ऐं क्लीं सौः मन्त्रमगिष्टीर्वः
ॐ ऐं क्लीं सौः मन्त्रबन्ध्राजीर्वः ॐ ऐं क्लीं सौः मानुषाराध्याजीर्वः ॐ ऐं क्लीं सौः मागधेश्वरीर्वः ॐ ऐं क्लीं सौः मौनिभरताजीर्वः ॐ ऐं क्लीं सौः मञ्जुभाषिण्यीर्वः ॐ ऐं क्लीं सौः मधुराराध्याजीर्वः ॐ ऐं क्लीं सौः शोणितप्रजाजीर्वः ॐ ऐं क्लीं सौः मङ्गलागाराजीर्वः ॐ ऐं क्लीं सौः मदनावद्धीर्वः ॐ ऐं क्लीं सौः साध्यकमिताजीर्वः ॐ ऐं क्लीं सौः मानसार्चिताजीर्वः ॐ ऐं क्लीं सौः राज्यरसिकाजीर्वः ॐ ऐं क्लीं सौः रामपूजिताजीर्वः ॐ ऐं क्लीं सौः रात्रिज्योत्स्नाजीर्वः ॐ ऐं क्लीं सौः रात्रिलालिन्यीर्वः ॐ ऐं क्लीं सौः रथमध्यस्थाजीर्वः ॐ ऐं क्लीं सौः रम्यविग्रहाजीर्वः ॐ ऐं क्लीं सौः पूर्वपुण्येशाजीर्वः ॐ ऐं क्लीं सौः पृथुकप्रजाजीर्वः ॐ ऐं क्लीं सौः वडकाराध्याजीर्वः ॐ ऐं क्लीं सौः वडवासिन्यीर्वः ॐ ऐं क्लीं सौः वरधाराट्याजीर्वः ॐ ऐं क्लीं सौः वज्रवल्लभीर्वः ॐ ऐं क्लीं सौः नारदनदाजीर्वः ॐ ऐं क्लीं सौः नन्दिपूजिताजीर्वः ॐ ऐं क्लीं सौः उद्बलाङ्कीर्वः ॐ ऐं क्लीं सौः उद्भवेश्वरनीर्वः ॐ ऐं क्लीं सौः नागगमनाजीर्वः ॐ ऐं क्लीं सौः नामरूपिण्यीर्वः ॐ ऐं क्लीं सौः सत्यसङ्कल्पाजीर्वः ॐ ऐं क्लीं सौः सोमभूषणाजीर्वः ॐ ऐं क्लीं सौः योगपूज्याजीर्वः ॐ ऐं क्लीं सौः योगगोचराजीर्वः ॐ ऐं क्लीं सौः योगवन्दिताजीर्वः ॐ ऐं क्लीं सौः योगिवन्ध्याजीर्वः ॐ ऐं क्लीं सौः योगिपूजिताजीर्वः ॐ ऐं क्लीं सौः ब्रह्मगायत्रीर्वः ॐ ऐं क्लीं सौः ब्रह्मवन्दिताजीर्वः ॐ ऐं क्लीं सौः रत्नभवनाजीर्वः ॐ ऐं क्लीं सौः रुद्रपूजिताजीर्वः ॐ ऐं क्लीं सौः चित्रवदनाजीर्वः ॐ ऐं क्लीं सौः चारुहासिन्नीर्वः ॐ ऐं क्लीं सौः चिन्तितागाराजीर्वः ॐ ऐं क्लीं सौः चिन्तितार्थदाजीर्वः ॐ ऐं क्लीं सौः ऐश्वदेवेशीर्वः ॐ ऐं क्लीं सौः विश्वनाजिकाजीर्वः ॐ ऐं क्लीं सौः ओकवन्ध्याजीर्वः ॐ ऐं क्लीं सौः ओकरूपिण्यीर्वः ॐ ऐं क्लीं सौः दण्डिनीपूज्याजीर्वः ॐ ऐं क्लीं सौः दुरतिक्रमाजीर्वः ॐ ऐं क्लीं सौः मन्त्रिणीसेव्याजीर्वः ॐ ऐं क्लीं सौः मानवर्धिन्नीर्वः ॐ ऐं क्लीं सौः वाणिवन्ध्याजीर्वः ॐ ऐं क्लीं सौः वागधीश्वरीर्वः ॐ ऐं क्लीं सौः वाममार्गस्थाजीर्वः ॐ ऐं क्लीं सौः वारुणीप्रजाजीर्वः ॐ ऐं क्लीं सौः लोकवन्ध्याजीर्वः ॐ ऐं क्लीं सौः लोकसौन्दर्याजीर्वः ॐ ऐं क्लीं सौः लोकनाजिकाजीर्वः ॐ ऐं क्लीं सौः हंसगमनाजीर्वः ॐ ऐं क्लीं सौः हंसपूजिताजीर्वः ॐ ऐं क्लीं सौः मदिरामोधाजीर्वः ॐ ऐं क्लीं सौः महदर्चिताजीर्वः ॐ ऐं क्लीं सौः ज्ञानगम्भ्याजीर्वः ॐ ऐं क्लीं सौः ज्ञानवर्धिन्नीर्वः ॐ ऐं क्लीं सौः धनधान्याट्याजीर्वः ॐ ऐं क्लीं सौः दैर्घ्यधाजिन्नीर्वः ॐ ऐं क्लीं सौः साध्यवरदाजीर्वः ॐ ऐं क्लीं सौः साधुवन्दिताजीर्वः ॐ ऐं क्लीं सौः जयप्रत्याजीर्वः ॐ ऐं क्लीं सौः विजयप्रदाजीर्वः ॐ ऐं क्लीं सौः वीरसंसेव्याजीर्वः ॐ ऐं क्लीं सौः वीरपूजिताजीर्वः ॐ ऐं क्लीं सौः वीरमात्रेर्वः ॐ ऐं क्लीं सौः वीरसन्नुताजीर्वः ॐ ऐं क्लीं सौः सच्चिदानन्दाजीर्वः ॐ ऐं क्लीं सौः सद्गतिप्रदाजीर्वः ॐ ऐं क्लीं सौः बण्डभद्रग्नीर्वः ॐ ऐं क्लीं सौः दैत्यवर्धिन्नीर्वः ॐ ऐं क्लीं सौः बण्डदर्भग्नीर्वः ॐ ऐं क्लीं सौः बण्डराशिन्नीर्वः ॐ ऐं क्लीं सौः सरपदवनाजीर्वः ॐ ऐं क्लीं सौः शत्रुमर्धिन्नीर्वः ॐ ऐं क्लीं सौः सत्यसन्तुष्टाजीर्वः ॐ ऐं क्लीं सौः सर्वसाक्षिण्नीर्वः ॐ ऐं क्लीं सौः सम्प्रदायज्ञाजीर्वः ॐ ऐं क्लीं सौः सकलेष्टदाजीर्वः ॐ ऐं क्लीं सौः सज्जननुधाजीर्वः ॐ ऐं क्लीं सौः हतदानवाजीर्वः ॐ ऐं क्लीं सौः स्वजनन्नीर्वः ॐ ऐं क्लीं सौः विश्वमोहिन्नीर्वः ॐ ऐं क्लीं सौः सर्वदेवेशीर्वः ॐ ऐं क्लीं सौः सर्वमङ्गलाजीर्वः ॐ ऐं क्लीं सौः मारमन्द्रस्ताजीर्वः ॐ ऐं क्लीं सौः मदनार्चिताजीर्वः ॐ ऐं क्लीं सौः मदगूर्णाङ्कीर्वः ॐ ऐं क्लीं सौः कामपूजिताजीर्वः ॐ ऐं क्लीं सौः मन्त्रकोशस्थाजीर्वः ॐ ऐं क्लीं सौः मन्त्रपीठकाजीर्वः ॐ ऐं क्लीं सौः मणिधावाट्याजीर्वः ॐ ऐं क्लीं सौः कुलसुन्दरजीर्वः ॐ ऐं क्लीं सौः मातृमध्यस्थाजीर्वः ॐ ऐं क्लीं सौः मोक्षदाजिन्दीर्वः ॐ ऐं क्लीं सौः मीननगनाजीर्वः ॐ ऐं क्लीं सौः दपनपूजिताजीर्वः ॐ ऐं क्लीं सौः गाढिकाराध्याजीर्वः ॐ ऐं क्लीं सौः गौरिकप्रजाजीर्वः
ॐ ऐं क्लीं सौः मोहनाकाराजीर्वः ॐ ऐं क्लीं सौः सर्वमोहिनीर्वः ॐ ऐं क्लीं सौः त्रिपुरादेवीर्वः ॐ ऐं क्लीं सौः त्रिपुरेश्वरीर्वः ॐ ऐं क्लीं सौः देशिकाराध्याजीर्वः ॐ ऐं क्लीं सौः देशिकप्रजाजीर्वः ॐ ऐं क्लीं सौः मातृचक्रेश्रीर्वः ॐ ऐं क्लीं सौः वर्णरूपिण्यर्वः ॐ ऐं क्लीं सौः त्रिबीजात्मकश्रीवारात्रिवसुन्दरी नमो नमः नानाविधपरिमलपत्रपुष्पाणि मूलमन्त्रदर्शति नामार्चनं सम्पूर्णम् ॐ जातवेदसे सुनवाम सोममराधीयतो नतः दिवेतः सनःपर्षदुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मबलेषु दुष्टां दुर्गां देवीहुं चरणमहं प्रपद्ये सुतरशितरसे नमः अग्ने त्वं भारजानं व्योहस्मान् स्वस्तिभिर्दुर्गाणि विश्वाः भूश्च पृथ्वी बहुलानवुर्वी भवाधोका यदनजाययोः विश्वानि नो दुर्गः जातवेदस्यन्तं ननावादुरितातिवृषीम् अग्ने त्रिवन्मनसा गृणानोः अस्माकं भूत्यविधादनूनां प्रधानासितकुं सहमानमुग्रमग्निहिं हुवेम परमात् सदस्तात् सनःपर्षदुर्गाणि विश्वाक्षामद्धेवो अधिदुरिधात्यग्निः वृत्नोषिकमेत्योद्धरेषु जनाश्चहोदानं यश्च सुत्सीं स्वाञ्जाहग्नेदर्वं विप्रगस्वास्मप्यञ्च सौभगमागजस्व गोभिर्जुष्टमयि जोनिषिक्तं तवेहेन्द्रविष्णोरनुसंचरेम नागस्य पृष्ठमपि शुम्भसानो वैष्णवीं लोकैहमातयन्तां काध्याजनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गी प्रचोदयात् ॐ अस्य श्रीबालाखड्गमाला महामन्त्रस्य श्रीमेधादक्षिणामूर्तिऋषिः गायत्री छन्दः श्रीबालात्रिवसुन्दरी देवता ऐं बीजं क्लीं शक्तिः सौः कीलकं श्रीबालाखड्गमाला महामन्त्रजपे विनियोगः ॐ ऐं अङ्गुष्ठाभ्यां नमः क्लीं तर्जनीभ्यां नमः सौः मध्यमाभ्यां नमः ऐमनामिकाभ्यां नमः क्लीं कर्टिकाभ्यां नमः सौः करतलकरपृष्ठाभ्यां नमः ॐ ऐं हृदयाज नमः क्लीं शिरसे स्वाहा सौः शिखाजी विषडे ऐं कवचाजं क्लीं नेत्रत्रयाज ओषट् क्लीं अस्त्रा सौः अस्त्राजपट्भूर्भुवस्वरोम् इति दिग्बन्तः ध्यानं बालभानुप्रतीकासां पराशुकुसुमप्रभां कमलागतनेत्रां तां विधिविष्णुशिवस्तुतां बिभ्रतीमिक्षुशाभं च पुष्पौकं पाशपङ्कुशं नमामि ललितां बालां त्रिपुरामिष्टसिद्धितां लं पृथिव्यात्मिकाजी गन्धं समर्पयामि अहम् आकाशात्मिकाजी पुष्पैः पूजयामि यं वायुवात्मिकाय धूमाग्रापयामि तं वन्यात्मिकाय दीपं दर्शयामि मम अमृतात्मिकाय अमृतं महानैवेद्यं निवेदयामि संसर्वात्मिकाजी ताम्बूलादिसमस्तोपचारान् समर्पयामि अथ खड्गमाला प्रारम्भः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः नमः श्रीबालात्रिपुरसुन्दरी हृदयदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामे दिव्योगाख्यगुरुरूपिणी प्रकाशानन्दनाथमयीं परमेशानन्दनाथमयी परशिवानन्दमयी कामेश्वरानन्दमयी मोक्षानन्दमयी कामानन्दमयी अमृतानन्दमयी सिद्धोगाख्यगुरुरूपिणीं ईशानमयी तत्पुरुषमयी अघोरमयी वामदेवमयी सत्योजातमयी मानवगाख्यगुरुरूपिणी गगनानन्दमयी विश्वानन्दमयी विमलानन्दमयी मदनानन्दमयी आत्मानन्दमयी प्रजानन्दमयी गुरुचतुष्टयरूपिणी गुरुमयी परमगुरुमयी परात्परगुरुमयी परमेट्टिगुरुमयी सर्वज्ञे नित्यतृप्ते अनादिबोधे स्वतन्त्रे नित्यमरप्ते रतिमयी प्रीतिमयी मनोभवामयी सर्वसंक्षोभणभाणमयी सर्वविद्रावणभाणमयी सर्वाकर्षणभाणमयी वशीकरणभाणमयी उन्मादनभाणमयी काममयी मन्मथमयी गन्धर्पमयी मकरध्वजमयी मनोभवमयी शुभकामयी भकामयी भगसर्भिणीमयी भगमालामयी अनङ्कामयी अनङ्ककुसुमामयी अनङ्कमेखलामयी अनङ्कवदनामयी ब्राह्मीमयी माहेश्वरीमयी कौमारीमयी वैष्णवीमयी वाराहीमयी इन्द्राणीमयी चामुण्डामयी महालक्ष्मीमयी असिताङ्कमयी रुरुमयी चण्डमयी क्रोधमयी उन्मत्तमयी कपालमयी भीषणमयी संहारमयी कामरूपपीठमयी मरजपीठमयी कुलनागगिरिपीठमयी पुरान्तकपीठमयी सौहारपीठमयी जालन्तरपीठमयी उद्यानपीठमयी देवीकोटपीठमयी हेतुकमयी त्रिपुरान्तकमयी वेतारमयी अग्निजिह्वमयी कालान्तकमयी कपालमयी एकपादमयी भीमरूपमयी मरजमयी हाटकेश्वरमयी इंद्रमयी अग्निमयी यममयी नरुदमयी वरुणमयी वाजुमयी कुबेरमयी ईशानमयी ब्रह्ममयी अनन्तमयी वज्रमयी शक्तिमयी दण्डमयी खड्गमयी भाणमयी
पासमजी अंकुशमजी गदामजी त्रिशूलमजी पद्ममजी चक्रमजी श्री श्री बाला त्रिपुरसुंदरी सर्वानंदमजी नमस्ते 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 स्वाहा सौ क्लीं ऐं बाला त्रिपुरसुंदरी खड्गमाला स्तोत्रं संपूर्णम् सर्वेषां धूपदीप नैवेद्यादीनाराध्य ओम ओम दशांकं कुंभलं रूपं शकं तद्विषवनोहरमाध्येय सर्वदेवानां धूपोजं प्रतिगृह्यताम् ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः सौभाग्ययोगभालादरसुन्दरजीरमो नमः सुगन्धधूपमाघ्रापजामि धूपानन्तरमाजपनीचं समर्पयामि साध्यं त्रिवत्तिसंयुक्तं मन्येना योजितं मजा गृहाणमङ्गलं दीपं त्रैलोक्यविरापहम् ओम ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः सौभाग्ययोगभालादरसुन्दरजीरमः ज्ञानप्रदोषदीपं दर्शयामि धूपदीपानन्तरम् आचमनीयं समर्पयामि नैवेद्यं प्रोक्षपरिशिष्यान् ॐ भूर्भुवः स्वः अन्नं चतुर्विधं स्वादरथी हृद्यसमन्वितं भक्षपोज्यसमायुक्तं नैवेद्यं प्रतिगृह्यताम् ॐ ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः योगभालादरसुन्दरजीरमः ओम प्रथमात्तिकाजीर्मः द्वितीयात्तिकाजीर्मः तृतीयात्तिकाजीर्मः चतुर्थीयात्तिकाजीर्मः पञ्चमात्तिकाजीर्मः षष्ठात्तिकाजीर्मः बालात्रिसुन्दरजीर्मो नमः इदम् अमृतोपहारं पायसं क्षीरपायसं निवेदयामि अनन्तरम् आचमनीयं समर्पयामि भूर्भुवस्सुवः फलेन फलितं सर्वं त्रैलोक्यं चराचरं बलस्याश्च प्रदानेन सबलाश्च मनोरथाः सौभाग्ययोगभालादरसुन्दरजीरमो नमः नारिकेलगण्डध्वजं कदलीफलं बहुबीजफलं सर्वत्रमृतं निवेदयामि निवेदनानन्तरम् आचमनीयं समर्पयामि ॐ भूर्भुवः स्वः पूगीवरसमायुक्तं नागवल्लिजलेरितं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां सौभाग्ययोगभालादरसुन्दरजीरमः कर्पूरताम्बूलं निवेदयामि अनन्तरम् आचमनीयं समर्पयामि अथ कर्पूरज्योतिः ओम बहुस्वै बह्वस्वाजी बह्वजाधिकाजी बहुह्रीष्यवाजी बहुमारजलाजी बहुहिरण्याजी बहुहस्तिकाजी बहुराजपूर्णाजी रुजमन्त्री बहुराजस्वोधाजी राजास्ति कन्यकाजी विष्णुलीला विनोदिनी भालात्रिलोचनात् श्री ऐं क्लीं सौः सौ क्लीं ऐं क्लीं सौः श्री सौभाग्ययोगभालादरसुन्दरजै नमो नमः कर्पूरनीराजनं सन्दर्शयामि अनन्तरम् आचमनीयं समर्पयामि दिव्यरक्षान् धारयामि ॐ हर Please take the Panchamaga Karpurarthi. योपां पुष्पं वेधा पुष्पवान् वजावाहन् वसुमान् भवति चन्द्रमावाम् अपां पुष्पं पुष्पवान् वजावाहन् वसुमान् भवति यजेभं वेताजोपामाजितरं वेथा आयतनभान् भवति अग्निर्वापामाजितरम् आयतनभान् भवति वाजुर्वापामाजितरम्
आयतनवान् भवति यसो वै तपन्नपामायतनम् आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति पर्जन्योपापामायतनम् आयतनवान् भवति संवत्सरोपापामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेदा आयतनवान् भवति यावो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेदा जोहोत्सुनाभं प्रतिष्ठितां वेदावृत्येव तिष्ठति राजाधिराजाय प्रसङ्ख्यशाहिने नमो भजं वैः श्रवणाय कुर्महे समे कामान् कामकामाय मुख्यं कामेश्वरो वैः श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरस्य परस्य महेश्वरः सौभाग्ययोगभालाद्रभन्तर्जी नमः वेदोक्तमनुरूपाञ्जलिं समर्पयामि प्रार्थ्यां सर्वाभाता प्रसवनं त्रैलोक्यस्य गिरेश्वरी एवमेव त्वजाकार्यम् अस्मद्भिर्विनाशनम् इति सम्प्रार्थ्य अनया पूजया श्रीसौभाग्ययोगभालाद्रभन्तर्जिं भा प्रीयताम्। ॐ सृज मे भावरुन्धे शीते वाते पुनर्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे ॐ हिरण्यपात्रं वधोः पूर्णं दधाति वदं योऽसानीति ये कथा ब्रह्मण उपहरति ये कथैव यजमान आजुस्तेजो दधाति शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति श्रीर्वत्सस्वमाजुष्यमारोहोग्यमावीता स्वभामानं महीयतेः धान्यं धनं वसुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः श्रीसौभाग्ययोगभालाद्रभन्तर्यम्बिका प्रसादफलसिद्धिरस्तु। Please take the goddess Bala Tripura Sundari Puja Prasada. So, we successfully completed the Navaratri Day 1 Goddess Bala Tripura Sundari Tirusati Puja. We specially thanks our registered devotees who participated in this event and made more auspicious. Thanks for choosing us. Thanks for watching. Thanks for your participation.